ॐ श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादं शङ्करं लोकशङ्करं शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः। श्रीमद्भगवद्गीता शांकर भाष्यम षष्ठोऽध्यायः। अतीतानन्तराध्यायान्ते ध्यानयोगस्य सम्यक् दर्शनं प्रति अन्तरङ्गस्य सूत्रभूताः श्लोकाः स्पर्शान् कृत्वा बहिः इत्यादयः उपदिष्टाः। तेषां वृत्तिस्थानीयः अयं षष्ठोऽध्यायः आरभ्यते। तत्र ध्यानयोगस्य बहिरंगं कर्म इति। यावत् ध्यानयोगारोहणसमर्थः तावत् गृहस्थेन अधिकृतेन कर्तव्यं कर्म इत्यतः तत् स्तौति अनाश्रितः इति। ननु किमर्थं ध्यानयोगारोहणसीमाकरणं यावता अनुष्ठेयमेव विहितं कर्म यावत् जीवम् न आरुरुक्षोर्मुनेर्योगं कर्मकारणमुच्यते इति विशेषणात्। आरूढस्य च शमेन एव सम्बन्धकरणात्। आरुरो आरुरुक्षोः आरूढस्य च शमः कर्म च उभयं कर्तव्यत्वेन अभिप्रेतं चेत् स्यात् तदा आरुरुक्षोः आरूढस्य च इति शम कर्म विषयभेदेन विशेषणं विभागकरणञ्च अनर्थकं स्यात्। तत्र आश्रमिणां कश्चित् योगमारुरुक्षुः भवति आरूढश्च कश्चित् अन्ये न आरुरुक्षवः न च आरूढाः तान् अपेक्ष आरुरुक्षोः आरूढस्य च इति विशेषणम्। विभागकरणं च उपपद्यत एव इति चेत् न तस्यैव इति वचनात्। पुनः योगग्रहणाच्च योगारूढस्य इति। यः आसीत् पूर्वं योगमारुरुक्षुः तस्य एव आरूढस्य शमः एव कर्तव्यः कारणं योगफलं प्रति उच्यते इति। अतः न यावज्जीवं कर्तव्यत्वप्राप्तिः कस्यचिदपि कर्मणः योग विभ्रष्टवचनाच्च गृहस्थस्य चेत् कर्मिणः योगः विहितः। षष्ठे अध्याये सः योग विभ्रष्टः अपि कर्मगतिं कर्मफलं प्राप्नोति इति तस्य नाशाशंका अनुपपन्ना स्यात्। अवश्यं हि कृतं कर्म काम्यं नित्यं वा मोक्षस्य नित्यत्वात् अनारभ्यत्वे स्वं फलम् आरभत एव। नित्यस्य च कर्मणः
वेदप्रामाणावबुद्धत्वात् फलेन भवितव्यम् इति अवोचाम। अन्यथा वेदस्य आनर्थक्यप्रसङ्गात् इति न च कर्मणि सति उभय विभ्रष्ट वचनम् अर्थवत् कर्मणः विभ्रंशकारणानुपपत्तेः कर्म कृतम् ईश्वरे सन्न्यस्य इत्यतः कर्तुः कर्मफलं नारभतः इति चेत् न ईश्वरे सन्न्यासस्य अधिकतरफलहेतुत्वोपपत्तेः मोक्षाय एव इति चेत् स्वकर्मणां कृतानाम् ईश्वरे सन्न्यासः मोक्षाय एव न फलान्तराय योगसहितः योगाच्च विभ्रष्टः इत्यतः तं प्रति नाशाशंका युक्ता एव इति चेत् न एकाकी यतचित्तात्मा निराशीरपरिग्रहः ब्रह्मचारी व्रते स्थितः इति कर्मसन्न्यासविधानात् न च अत्र ध्यानकाले स्त्री सहायत्वाशंका येन एकाकित्वं विधीयते न च गृहस्थस्य निराशीरपरिग्रहः इत्यादि वचनम् अनुकूलम् उभय विभ्रष्ट प्रश्नानुपपत्तेश्च अनाश्रितम् इत्यनेन कर्मिणः एव सन्न्यासित्वं योगित्वं च उक्तम् प्रतिषिद्धं च निरग्नेः अक्रियस्य च सन्न्यासित्वं योगित्वं च इति चेत् न ध्यानयोगं प्रति बहिरङ्गस्य यतः कर्मणः फलाकाङ्क्षा सन्न्यासस्तुतिपरत्वात् न केवलं निरग्निः अक्रियः एव सन्न्यासी योगी च किं तर्हि कर्म्यपि कर्मफलासङ्गं सन्न्यस्य कर्मयोगम् अनुतिष्ठन् सत्त्वशुद्ध्यर्थं सः सन्न्यासी च योगी च भवति इति स्तूयते न च एकेन वाक्येन कर्मफलासङ्गसन्न्यासस्तुतिः चतुर्थाश्रमप्रतिषेधश्च उपपद्यते न च प्रसिद्धं निरग्नेः अक्रियस्य परमार्थसन्न्यासिनः श्रुतिस्मृतिपुराणेतिहासयोगशास्त्रेषु विहितं सन्न्यासित्वं योगित्वं च प्रतिषेधति भगवान् स्ववचनविरोधाच्च सर्वकर्माणि मनसा सन्न्यस्य नैव कुर्वन् कारयन् आस्ते मौनी सन्तुष्टो येन केनचित् अनिकेतः स्थिरमतिः विहाय कामान्यः सर्वान् पुमांश्चरति निःस्पृहः सर्वारम्भपरित्यागी इति च तत्र तत्र भगवता स्ववचनानि दर्शितानि तैः विरुध्येत चतुर्थाश्रमप्रतिषेधः तस्मात् मुनेः योगम् आरुरुक्षोः प्रतिपन्नगार्हस्थस्य अग्निहोत्रादिकर्म फलनिरपेक्षम् अनुष्ठीयमानम् ध्यानयोगारोहणसाधनत्वं सत्त्वशुद्धिद्वारेण प्रतिपद्यते इति सः सन्न्यासी च योगी च इति स्तूयते श्रीभगवानुवाच अनाश्रितः कर्मफलं कार्यं कर्म करोति यः
स सन्न्यासी च योगी च न निरग्निर्न चाक्रियः अनाश्रितः न आश्रितः अनाश्रितः किं कर्मफलं कर्मणां फलं कर्मफलं यत् तत् अनाश्रितः कर्मफलतृष्णारहितः इत्यर्थः यो हि कर्मफले तृष्णावान् सः कर्मफलमाश्रितः भवति अयं तु तद्विपरीतः अतः अनाश्रितः कर्मफलम् एवं भूतः सन् कार्यं कर्तव्यं नित्यं काम्यविपरीतम् अग्निहोत्रादिकं कर्म करोति निवर्तयति यः कश्चित् ईदृशः कर्मी सः कर्मन् कर्म्यन्तरेभ्यः विशिष्यते इति एवम् अर्थम् आह स सन्न्यासी च योगी च इति सन्न्यासः परित्यागः सः यस्य अस्ति सः सन्न्यासी च योगी च योगः चित्तसमाधानं सः यस्य अस्ति सः योगी च इति एवं गुणसम्पन्नः अयं मन्तव्यः न केवलं निरग्निः अक्रियः एव सन्न्यासी योगी च इति मन्तव्यः निर्गताः अग्नयः कर्माङ्गभूताः यस्मात् सः निरग्निः अक्रियश्च अनग्निसाधना अपि अविद्यमानाः क्रियाः तपोदानादिकाः यस्य असौ अक्रियः ननु च निरग्नेः अक्रियस्य एव श्रुतिस्मृतियोगशास्त्रेषु सन्न्यासित्वं योगित्वं च प्रसिद्धम् कथम् इह साग्नेः सक्रियस्य च सन्न्यासित्वं योगित्वं च अप्रसिद्धम् उच्यते इति न एषः दोषः कयाचित् गुणवृत्त्या उभयस्य सम्पिपादयिषितत्वात् तत् कथम् कर्मफलसङ्कल्पसन्न्यासात् सन्न्यासित्वं योगाङ्गत्वेन च कर्मानुष्ठानात् कर्मफलसङ्कल्पस्य च चित्तविक्षेपहेतोः परित्यागात् योगित्वं च इति गौणम् उभयम् न पुनः मुख्यं सन्न्यासित्वं योगित्वं च अभिप्रेतम् इति एतम् अर्थं दर्शयितुम् आह यं सन्न्यासमिति प्राहुः योगं तं विद्धि पाण्डव न ह्य न ह्यसङ्कल् न ह्यसन्न्यस्तसङ्कल्पः योगी भवति कश्चन यं सर्वकर्म तत्फलपरित्यागलक्षणं परमार्थसन्न्यासं सन्न्यासम् इति प्राहुः श्रुतिस्मृतिविदः योगं कर्मानुष्ठानलक्षणं तं परमार्थसन्न्यासं विद्धि जानीहि हे पाण्डव कर्मयोगस्य प्रवृत्तिलक्षणस्य तद्विपरीतेन निवृत्तिलक्षणेन परमार्थसन्न्यासेन कीदृशं सामान्यम् अङ्गीकृत्य तद्भावः उच्यते इति अपेक्षायाम् इदम् उच्यते अस्ति हि परमार्थसन्न्यासेन सादृशं कर्तृद्वारकं कर्मयोगस्य यः हि परमार्थसन्न्यासी सः त्यक्तसर्वकर्मसाधनतया सर्वकर्मतत्फलविषयं सङ्कल्पं प्रवृत्तिहेतुकामकारणं सन्न्यस्यति अयम् अपि कर्मयोगी कर्म कुर्वाणः एव फलविषयं सङ्कल्पं सन्न्यस्यति इति एतम् अर्थं दर्शयिष्यन् आह
न हि यस्मात् असन्न्यस्तसङ्कल्पः असन्न्यस्तः अपरित्यक्तः फलविषयः सङ्कल्पः अभिसन्धिः येन सः असन्न्यस्तसङ्कल्पः कश्चन कश्चिदपि कर्मी योगी समाधानवान् भवति न संभवति इत्यर्थः। फलसंकल्पस्य चित्तविक्षेपहेतुत्वात् तस्मात् यः कश्चन कर्मी संन्यस्तफलसंकल्पः भवेत् सः योगी समाधानवान् विक्षिप्तचित्तः भवेत्। चित्तविक्षेपहेतोः फलसंकल्पस्य संन्यस्त संन्यस्तत्वादित्यभिप्रायः। एवं परमार्थसन्न्यासकर्मयोगयोः कर्तृद्वारकं सन्न्याससामान्यम् अपेक्ष्य यं सन्न्यासमिति प्राहुः योगं तं विद्धि पाण्डव इति। कर्मयोगस्य स्तुत्यर्थं सन्न्यासत्वम् उक्तम्। ध्यानयोगस्य फलनिरपेक्षः कर्मयोगः बहिरङ्गं साधनम् इति तं सन्न्यासत्वेन स्तुत्वा अधुना कर्मयोगस्य ध्यानयोगसाधनत्वं दर्शयति। आरुरुक्षोर्मुनेर्योगं कर्म कारणमुच्यते योगारूढस्य तस्यैव शमः कारणमुच्यते। आरुरुक्षोः आरूढुम् इच्छतः अनारूढस्य ध्यानयोगे अवस्थातुम् अशक्तस्य एव इत्यर्थः। कस्य तस्य आरुरुक्षोः मुनेः कर्मफलसन्न्यासिनः इत्यर्थः। किमारुरुक्षोः योगं कर्म कारणं साधनम् उच्यते योगारूढस्य पुनः तस्यैव शमः उपशमः सर्वकर्मभ्यः निवृत्तिः कारणं योगारूढस्य साधनम् उच्यते इत्यर्थः। यावत् यावत् कर्मभ्यः उपरमते तावत् तावत् निरायासस्य जितेन्द्रियस्य चित्तं समाधीयते। तथा सति सः झटिति योगारूढः भवति। तथा च उक्तं व्यासेन नैतादृशं ब्राह्मणस्यास्ति वित्तं यथैकता समता सत्यता च शीलं स्थितिः दण्डनिधानमार्जवम् ततस्ततश्चोपरमः क्रियाभ्यः इति। अथ इदानीं कदा योगारूढः भवति इति उच्यते। यदा हीनेन्द्रियार्थेषु न कर्मस्वनुषज्यते सर्वसङ्कल्पसन्न्यासी योगारूढस्तदोच्यते। यदा समाधीयमानचित्तः योगी हि इन्द्रियार्थेषु इन्द्रियाणाम् अर्थाः शब्दादयः तेषु इन्द्रियार्थेषु कर्मसु च नित्यनैमित्तिककाम्यप्रतिषिद्धेषु प्रयोजनाभावबुद्ध्या न अनुषज्यते अनुषङ्गं कर्तव्यता बुद्धिं न करोति इत्यर्थः। सर्वसंकल्पसन्न्यासी सर्वान् संकल्पान् इहामुत्रार्थकामहेतून् सन्न्यासितुं शीलम् अस्य इति। सर्वसंकल्पसन्न्यासी योगारूढः प्राप्तयोगः इति एतत् तदा तस्मिन् काले उच्यते। सर्वसंकल्पसन्न्यासी इति वचनात् सर्वांश्च कामान् सर्वाणि च कर्माणि
सन्न्यस्येदित्यर्थः। सन्न्यस्येत् इति इत्यर्थः। सन्न्यस्येत् इति अर्थः। संकल्पमूलाः हि सर्वे कामाः। सर्व संकल्पमूलः कामो वै यज्ञाः संकल्पसम्भवाः। काम जानामि ते मूलं संकल्पात् किल जायसे। न त्वां संकल्पयिष्यामि तेन मे न भविष्यसि इत्यादि स्मृतेः। सर्वकाम परित्यागे च सर्वकर्मसन्न्यासः सिद्धः भवति। सः यथा कामो भवति तत् क्रतुर्भवति। यत् क्रतुर्भवति तत् कर्म कुरुते इत्यादि श्रुतिभ्यः। यद्य यद्यधि कुरुते जन्तुः तत्तत् कामस्य चेष्टितम् इत्यादि स्मृतिभ्यश्च। न्यायाच्च न हि सर्वसंकल्पसन्न्यासे कश्चित् स्पन्दितुम् अपि शक्तः। तस्मात् सर्वसंकल्पसन्न्यासी इति वचनात् सर्वान् कामान् सर्वाणि कर्माणि च त्याजयति भगवान्। यदा एवं योगारूढः तदा तेन आत्मा उद्धृतः भवति संसारादनर्थजातात्। संसारात् अनर्थजातात्। अतः उद्धरेदात्मनात्मानम्। आत्मानमवसादयेत्। आत्मैव ह्यात्मनो बन्धुः। रात्मैव रिपुरात्मनः। आत्मैव रिपुरात्मनः उद्धरेदात्मनात्मानम्। नात्मानमवसादयेत्। आत्मैव ह्यात्मनो बन्धुः। आत्मैव रिपुरात्मनः। उद्धरेत् संसारसागरनिमग्न आत्मना आत्मानं ततः उत ऊर्ध्वं हरेत्। उद्धरेत् योगारूढतामापादयेत् इत्यर्थः। योगारूढताम् आपादयेत् इत्यर्थः। न आत्मानम् अवसादयेत् न अधः नयेत् न अधः गमयेत्। आत्मा एव हि यस्मात् आत्मनः बन्धुः। न हि अन्यः कश्चित् बन्धुः यः संसारमुक्तये भवति। बन्धुः अपि तावत् मोक्षं प्रति प्रतिकूलः एव। स्नेहादि बन्धनायतनत्वात्। तस्मात् युक्तम् अवधारणम् आत्मैव ह्यात्मनो बन्धुः इति। आत्मैव रिपुः शत्रुः यः अन्यः अपकारी बाह्यः शत्रुः सः अपि आत्मप्रयुक्तः एव इति युक्तम् अवधारणम्। आत्मैव रिपुरात्मनः इति। आत्मा एव बन्धुः आत्मा एव रिपुः आत्मनः इत्युक्तम्। तत्र किं लक्षणः आत्मा आत्मनोः बन्धुः। किं लक्षणः वा आत्मा आत्मनोः रिपुः इत्युच्यते। बन्धुरात्मात्मनस्तस्य येनात्मैवात्मना जितः। आत्मनस्तु शत्रुत्वे वर्तेतात्मैव शत्रुवत्। अनात्मनस्तु शत्रुत्वे वर्तेतात्मैव शत्रुवत्। क्षम्यताम्। बन्धुरात्मात्मनस्तस्य येनात्मैवात्मना जितः। अनात्मनस्तु शत्रुत्वे वर्तेतात्मैव शत्रुवत्।
बन्धुः आत्मा आत्मनः तस्य तस्य आत्मनः सः आत्मा बन्धुः येन आत्मना आत्मा एव जितः आत्मा कार्यकरणसङ्घातः येन वशीकृतः जितेन्द्रियः इत्यर्थः अनात्मनस्तु अजितात्मनस्तु शत्रुत्वे शत्रुभावे वर्तेत आत्मैव शत्रुवत् यथा अनात्मा शत्रुः आत्मनः अपकारी तथा आत्मा अनात्मनः अपकारे वर्तते वर्तेत इत्यर्थः क्षम्यताम् जितात्मनः प्रशान्तस्य परमात्मा समाहितः शीतोष्णसुखदुःखेषु तथा मानापमानयोः जितात्मनः कार्यकरणसङ्घातः आत्मा जितः येन सः जितात्मा तस्य जितात्मनः प्रशान्तस्य प्रसन्नान्तःकरणस्य सतः सन्न्यासिनः परमात्मा समाहितः साक्षादात्मभावेन वर्तते इत्यर्थः किंच शीतोष्णसुखदुःखेषु तथा माने अपमाने च मानापमानयोः पूजापरिभवयोः समः स्यात् ज्ञानविज्ञानतृप्तात्मा कूटस्थो विजितेन्द्रियः युक्त इत्युच्यते योगी समलोष्टाश्मकाञ्चनः ज्ञान विज्ञान तृप्तात्मा ज्ञानं शास्त्रोक्तपदार्थानां परिज्ञानम् विज्ञानं तु शास्त्रतः ज्ञातानां तथैव स्वानुभवकरणं ताभ्यां ज्ञानविज्ञानाभ्यां तृप्तः सञ्जाताम्लप्रत्ययः आत्मा अंतःकरणं यस्य सः ज्ञानविज्ञानतृप्तात्मा कूटस्थः अप्रकम्प्यः भवति इत्यर्थः विजितेन्द्रियश्च यः ईदृशः युक्तः समाहितः इति सः उच्यते कथ्यते सः योगिः समलोष्टाश्मकाञ्चनः लोष्टाश्मकाञ्चनानि समानि यस्य सः समलोष्टाश्मकाञ्चनः किञ्च सुहृन्मित्रार्युदासीन मध्यस्थद्वेष्य बन्धुषु साधुष्वपि च पापेषु समबुद्धिर्विशिष्यते सुहृन्मित्रार्युदासीन मध्यस्थद्वेष्य बन्धुषु साधुष्वपि च पापेषु समबुद्धिर्विशिष्यते सुहृत् इत्यादि श्लोकार्धम् एकं पदम् सुहृत् इति प्रत्युपकारम् अनपेक्ष्य उपकर्ता मित्रं स्नेहवान् अरिः शत्रु उदासीनः न कस्यचित् पक्षं भजते मध्यस्थः यः विरुद्धयोः उभयोः हितैषी द्वेषः आत्मनः अप्रियः बन्धुः सम्बन्धी इत्येषु साधुषु शास्त्रानुवर्तिषु अपि च पापेषु प्रतिषिद्धकारिषु सर्वेषु एतेषु समबुद्धिः कः किंकर्मा इति अव्यापृतबुद्धिः इत्यर्थः विशिष्यते विमुच्यते इति वा पाठान्तरम् योगारूढानां सर्वेषाम् अयम् उत्तमः इत्यर्थः अतः एवं उत्तमफलप्राप्तये
योगी युञ्जीत सततम् आत्मानं रहसि स्थितः एकाकीयत चित्तात्मा निराशीरपरिग्रहः योगी ध्यायी युञ्जीत समादध्यात् सततं सर्वदा आत्मानं अंतःकरणं रहसि एकान्ते गिरिगुहादौ स्थितः सन् एकाकी असहायः असहायः रहसि स्थितः एकाकी च इति विशेषणात् सन्न्यासं कृत्वा इत्यर्थः यतचित्तात्मा चित्तम् अंतःकरणम् आत्मा देहश्च संयतौ यस्य सः यतचित्तात्मा निराशीः विततृणः अपरिग्रहः परिग्रहरि परिग्रहरहितः च इत्यर्थः सन्न्यासित्वे अपि त्यक्तसर्वपरिग्रहः सन् युञ्जीतः इत्यर्थः अथ इदानीं योगं युञ्जतः आसनाहारविहारादीनां योगसाधनत्वेन नियमः वक्तव्यः प्राप्तयोगस्य लक्षणं तत्फलादि च इत्यतः आरभ्यते तत्र आसनम् एव तावत् प्रथमम् उच्यते शुचौ देशे प्रतिष्ठाप्य स्थिरमासनमात्मनः नात्युच्छ्रितं नातिनीचं चैलाजिनकुशोत्तरम् शुचौ शुद्धे विविक्ते स्वभावतः संस्कारतः वा देशे स्थाने प्रतिष्ठाप्य स्थिरम् अचलम् आत्मनः आसनं नात्युच्छ्रितं न अतीव उच्छ्रितं न अपि अतिनीचं तच्च चैलाजिनकुशोत्तरं चैलम् अजिनं कुशाश्च उत्तरे यस्मिन् आसने तत् आसनं चैलाजिनकुशोत्तरम् पाठक्रमाद् विपरीतः अत्र क्रमः चैलादीनां प्रतिष्ठाप्य किम् तत्रैकाग्रं मनः कृत्वा यत यतचित्तेन्द्रियक्रियः उपविश्यासने युञ्जाद् योगमात्मविशुद्धये तत्र तस्मिन् आसने उपविश्य योगं युञ्जात् कथं सर्वविषयेभ्यः उपसंहृत्य एकाग्रं मनः कृत्वा यतचित्तेन्द्रियक्रियः चित्तं च इन्द्रियाणि च चित्तेन्द्रियाणि तेषां क्रियाः संयताः यस्य सः यतचित्तेन्द्रियक्रियः सः किमर्थं योगं युञ्जात् इत्याह आत्मशुद्धये अन्तःकरणस्य विशुद्ध्यर्थम् इत्येतत् बाह्यम् आसनम् उक्तम् अधुना शरीरधारणं कथम् इत्युच्यते समं कायशिरो ग्रीवं धारयन्नचलं स्थिरः सम्प्रेक्ष्य नासिकाग्रं स्वं दिशश्चानवलोकयन् समं कायशिरोग्रीवं कायश्च शिरश्च ग्रीवा च कायशिरोग्रीवं तत्समं धारयन् अचलं च समं धारयतः चलनं संभवति अतः विशिनष्टि अचलम् इति स्थिरः स्थिरो भूत्वा इत्यर्थः स्वं नासिकाग्रं सम्प्रेक्ष्य सम्यक् प्रेक्षणं दर्शनं कृत्वा एव इति इव शब्दः लुप्तः द्रष्टव्यः न हि स्वनासिकाग्रसं न हि
स्वनासिकाग्रसम्प्रेक्षणम् इह विधित्सितम् किं तर्हि चक्षुषः दृष्टिसन्निपातः सह च अंतःकरणसमाधानोपेक्षो विवक्षितः स्वनासिकाग्रसम्प्रेक्षणम् एव चेत् विवक्षितम् मनः तत्रैव समाधीयेत न आत्मनि आत्मनि हि मनसः समाधानं वक्ष्यति आत्मसंस्थं मनः कृत्वा इति तस्मात् इव शब्दलोपेन अक्ष्णोः दृष्टिसन्निपातः एव सम्प्रेक्ष्य इत्युच्यते दिशश्च अनवलोकयन् दिशां च अवलोकनम् अन्तराकुर्वन् इत्येतत् किञ्च प्रशान्तात्मा विगतभिः ब्रह्मचारी व्रते स्थितः मन मनः संयम्य मच्चित्तः युक्त आसीत मत्परः प्रशान्तात्मा विगतभिः ब्रह्मचारिव्रते स्थितः मनः संयम्य मच्चित्तः युक्त आसीत मत्परः प्रशान्तात्मा प्रकर्षेण शान्तः आत्मा अन्तःकरणं यस्य सः अयं प्रशान्तात्मा विगतभिः विगतभयः ब्रह्मचारिव्रते स्थितः ब्रह्मचारिणः व्रतं ब्रह्मचर्यं शुश्रूषाभिक्षान् गुरुशुश्रूषा भिक्षान्न भुक्त्यादि तस्मिन् स्थितः तदनुष्ठाता भवेत् इत्यर्थः किंच मनः संयम्य मनसः वृत्तिः उपसंहृत्य इति एतत् मन मच्चित्तः मच्चित्तः मयि परमेश्वरे चित्तं यस्य सः अयं मच्चित्तः युक्तः समाहितः सन् आसितः उपवेशेत् मत्परः अहं परः अहं परः यस्य सः अयं मत्परः भवति कश्चित् रागी स्त्रीचित्तः न तु स्त्रियम् एव परत्वेन गृह्णाति किं तर्हि राजानं महादेवं वा अयं तु मच्चित्तः मत्परश्च अथ इदानीं योगफलम् उच्यते ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ॐ शान्ति शान्ति शान्तिः